श्री दत्तात्रेय कवचम श्रीपादः पातु मे पादौ ऊरु सिद्धासनस्थितः प्राया दिगंबरो गुह्यं रुहरिः पातु मे कटिं नाभिं पातु जगस्त्रष्टा उदरं पातु दलोदरः कृपालुः पातु हृदयं षड्भुजः पातु मे भुजौ स्रक्कुंडी शूलडमरु शंखचक्रधरकरान् पातु कंठं कंबुकंठः सुमुखः पातु मे मुखं जिह्वां मे वेदवाक् पातु नेत्रं मे पातु दिव्यदृक् नासिकां पातु गंधात्मा पातु पुण्यश्रवाश्रुती ललाटं पातु हंसात्मा शिरः पातु जटाधरः कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः सर्वान्तरोऽन्तःकरणं प्राणान् मे पातु योगिराट् उपरिष्टाददस्ताश्च पृष्ठतः पार्श्वतो ग्रतः अन्तर्बहिश्च मां नित्यं नानारूपदरोऽवतु वर्जितं कवचे नान्यात् स्थानं मे दिव्यदर्शनः राजतः शत्रुतो हिंसा दुष्प्रयोगादितो मतः आदिव्यादिभयार्तिभ्यो दत्तात्रेयः सदावतु धनधान्यगृहक्षेत्रस्त्रीपुत्रपशुकिङ्करान् ज्ञातींश्च पातु मे नित्यम् अनसूयानन्दवर्धनः बालोन्मत्तपिशाचाबोध्युनिट्सन्दिषु पातु माम् भूतभौतिकमृत्युभ्यो हरिः पातु दिगम्बरः य एतद्दत्तकवचं सन्नह्यात् भक्तिभावितः सर्वानर्धविनिर्मुक्तो ग्रहपीडाविवर्जितः भूतप्रेतपिशाचाद्यैः देवैरप्यपराजितः भुक्त्वात्र दिव्यभोगान् सह देहान्ते तत्पदं व्रजेत् इति श्रीवासुदेवानन्दसरस्वतीस्वामिविरचित श्रीदत्तात्रेयकवचं सम्पूर्णम्।